జాతకరీత్యా శని నీచస్థితిలో ఉన్నను సత్ఫలితములు పొందుట కొరకు ఓం శ్రీ శని అష్టోత్తర శతనామావళి నీలాంజన సమాభాసం రవిపుత్రం యమాగ్రజం సంభూతం నమామి శనైశ్వరం ఓం శ్రీ शन्यष्टोत्तरशतनामावली ॐ शनैश्चराय नमः ॐ शान्ताय नमः ॐ सर्वाभीष्टप्रदायिने नमः ॐ शरण्याय नमः ॐ वरेण्याय नमः ॐ सर्वेशाय नमः ॐ सौम्याय नमः ॐ सुरव्याय नमः ॐ सुरलोकविहारिणे नमः ॐ सुकासनोपविष्टाय नमः ॐ सुन्दराय नमः ॐ गणाय नमः ॐ गणरूपाय नमः ॐ गणाभरणधारिणे नमः ॐ गणसारविलेपनाय नमः ॐ कज्योताय नमः ॐ मन्दाय नमः वों मन्दचेष्टाय नमः वों महनीयगुणात्मने नमः ॐ महेशाय नमः वों छायापुत्राय नमः वों मत्स्यपावनपादाय नमः ॐ शर्वाय नमः वं शरतूणीरदारिणे नमः ॐ चरस्थिरस्वभावाय नमः ॐ चञ्चलाय नमः ॐ नीलवर्णाय नमः ॐ नित्याय नमः ॐ नीलाञ्जननिभाय नमः ॐ नीलाम्बरविभूषाय नमः ॐ निश्चलाय नमः ॐ वेद्याय नमः ॐ विधिरूपाय नमः ॐ ं भूमये नमः वों वेदास्पदस्वभावाय नमः ॐ वज्रदेहाय नमः ॐ वैराज्यादाय नमः ॐ वीराय नमः ॐ वीतरोगभयाय नमः ॐ विपत्परं परेशाय नमः ॐ विश्वभञ्जाय नमः ॐ रुद्रवाहाय नमः ॐ गूडाय नमः ॐ कूर्माङ्गाय नमः ॐ कुरूपिणे नमः ॐ कुत्सिताय नमः ॐ गुणाय नमः ॐ गोचराय नमः ॐ अविद्यामूलनाशाय नमः ॐ विद्याविद्यास्वरूपिणे नमः वं आयुष्यकारणाय नमः वं आपदुद्धत्रे नमः वो विष्णुभक्ताय नमः वं वसिने नमः वं विविदागमवेदिने नमः वों विदिस्तुत्याय नमः वों वञ्याय नमः वों विरूपाक्षाय नमः वं वरिष्ठाय नमः वों गरिष्ठाय नमः वों वज्राङ्कुशधराय नमः वों वरदाय नमः वं अभयहस्ताय नमः वों वामनाय नमः वों, वामना वों ज्येष्ठपत्नीसमेताय नमः वं श्रेष्ठाय नमः वं अमितभाषिणे नमः वं कप्टौ गणाशकाय नमः वं आर्यपुष्टिदाय नमः ॐ स्तुच्याय नमः ॐ स्तोत्रगम्याय नमः ॐ भक्तिवस्याय नमः ॐ बानवे नमः ॐ बानुपुत्राय नमः ॐ भव्याय नमः ॐ पावनाय नमः ॐ धनुर्मण्डलसंस्थाय नमः ॐ दनदाय नमः ॐ धनुष्मते नमः वो तनुप्रकाशदेहाय नमः वो तामसाय नमः वो अशेषजनवञ्जाय नमः वों विशेषफलदायिने नमः वों वशीकृतजनेशाय नमः वो पशूनां पतये नमः वों केचराय नमः वों कगेशाय नमः वों गणनीलाम्बराय नमः ॐ काठिन्यमानसाय नमः ॐ आर्यगणस्तुत्याय नमः ॐ नीलच्छत्राय नमः ॐ नित्याय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ निरामयाय नमः ॐ निञ्याय नमः ॐ वन्दनीयाय नमः ॐ धीराय नमः ॐ दिव्यदेहाय नमः ॐ दीनार्तिहरणाय नमः ॐ दैन्यनाशकराय नमः ॐ आर्यजनगण्याय नमः ॐ क्रूराय नमः ॐ क्रूरचेष्टाय नमः ॐ कामक्रोधकराय नमः ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः ॐ परिपोषितभक्ताय नमः ॐ परभीतिहराय नमः ॐ भक्तसङ्गमनोभीष्टफलदाय नमः